ॐ गुरुभ्यो नमः। ॐ गुरुभ्यो नमः। अथ श्रीमन्नारायणीयम् शुक्लाम्बरधरौ विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। अथ ध्यानम्। पीताम्बरङ्करविराजितशङ्खचक्रकौमोदगी सरसिजं करुणासमुद्रं राधासहायमधिसुन्दरमन्दहासं वातालयेशमनिशमृति भावयामि। ॐ श्री गुरुभ्यो नमः। ॐ नमो भगवते वासुदेवाय। ॐ श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् प्रथमं दशकम् श्रीभगवन्महिमानुवर्णनम् शान्तानन्दावबोधात्मकम् अनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भाष्यमाणम् अस्पष्टं दृष्टमात्रे पुनरनुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुपवनपुरे अन्धभाग्यञ्जनानाम् एवं दुर्लभ्य वस्तुन्यपि सुलभतया हस्तलब्धेयतन्यत् तन्वा वाचा धिया वा भजति भजनः क्षुद्रतैव स्फुटेयम् एते तावद्वयन्तु स्थिरतरमनसा विश्वपीडावहत्यै निःशेषात्मनामेनं गुरुपवनपुराधीशमेवाश्रयामः। सत्त्वं यत्तत्पराभ्याम् अपरिकलनतो निर्मलन्तेन तावत् बोधैर्भूतेन्द्रियैस्ते वपुरति बहुशः श्रूयते व्यासवाक्यम् तत्स्वच्छत्वाद्य तच्छादितपरसुखचित्कर्पनिर्भासरूपम् तस्मिन् धन्या रमन्ते श्रुतिमतिमथुरेषु ग्रहे विग्रहे ते निष्कम्पे नित्यपूर्णे निरवधि परमानन्द पीयूषरूपे निर्लीनानेकमुक्तावलिसुखकतमे निर्मल ब्रह्म सिन्धौ कल्लोलोल्लासतुल्यं खलु विमलतरं सत्त्वमाहुस्तदात्मा कस्मानो निष्कलस्त्वं सकलहिति वचस्त्वत्कलास्वेव भूमन् निर्व्यापारोऽपि निष्कारणमज भजसे यत्क्रियामीक्षणाख्याम् तेनैवोदेति लीला प्रकृतिरसति कल्पाभिकल्पादिकाले तस्या संशुद्धमंशं कमपि तमतिरोधायकं सत्त्वरूपं सत्त्वं धृत्वा तथासि स्वमहिम विभवा वैकुण्ठरूपम् तत्ते प्रत्यग्रधार रथारादरललितकला यावलीकेलिकारं लावण्यस्यैकसारं श्रुतिजनदृशां पूर्णपुण्यावतारम् लक्ष्मीनिःशङ्कलीला निलयनममृतस्यन्तसन्तोहमन्तः सिञ्चत् सञ्चिन्तकानां वपुरनुकलये मारुतागारनाथ
कष्टादे सृष्टिचेष्टा बहुदर भवखेतावः जीवभाजाम् इत्येवं पूर्वमालोचितमधितमया नैव मद्याभिजाने नो चेज्जीवाः कथौ वा मथुरतरमिदं त्वद्वपुश्चित्रसाग्रम् नेत्रैश्रोत्रैश्च पीत्वा परमरससुधाम्भोधि पूरेरमेरन् नम्राणां सन्निधत्ते सततमपि पुरस्तैरनभ्यर्थितानपि तानभ्यक्तान् कामानजस्रम् वितरति परमानन्दसान्द्रां गतिं च इत्थन्निःशेषलभ्यो निरवधिकबलः पारिजातो हरे त्वं श्रोत्रन्तं शक्रवाणे तृमभिलषति व्यक्तमतीव्रजोऽयम् कारुण्यात् काममन्यं ददति खलु परे स्वात्मतस्त्वं विशेषात् ऐश्वर्यादीशते ये जगति परजने स्वात्मनोऽधीश्वरस्त्वम् त्वय्युच्चैरारमन्दी प्रतिपदमधुरे चेतनास्फीतभाग्या त्वं चात्मा राम एवेयतुलगुणगणाचार शौरी नमस्ते ऐश्वर्यं शङ्करादीश्वर विनियमनं विश्वतेजोहराणां तेजस्संहारि वीर्यं विमलमपि यशो निःस्पृहैश्चोपगीतम् अङ्गासङ्गा सदा श्रीरखिलविदसि न क्वापि ते शङ्गवाता तद्वातागारवासिं मुरहर भगवच्चब्द मुख्याश्रयोऽसि इति श्रीमन्नारायणीये भगवान् महिमानुवर्णनं नाम प्रथमं दशकं समाप्तम् नारायणाखिल गुरु भगवन् नमस्ते नारायणाखिल गुरु भगवन् नमस्ते अथ द्वितीयं दशकं श्रीभगवद्रूपवर्णनम् सूर्यस्पर्धिकिरीटमूर्ध्वतिलकप्रोद्भासि फालान्तरम् कारुण्याकुलनेत्रमाद्रहसितोल्लासं सुनासापुटम् गण्डोद्यन्मकराभकुण्डलयुगं कण्ठोज्ज्वलकौस्तुभम् त्वद्रूपौ वनमाल्यहारवतल श्रीवत्सदीप्तं भजे केयूराङ्गदकङ्कणोत्तममहारत्नाङ्गुलीयाङ्कित श्रीमद्बाहुचतुष्कसङ्गतगदा शङ्खारि पङ्केरुहाम् काञ्चित् काञ्चन काञ्चिलाञ्छिदलसद्पीताम्बरालम्बिनी आलम्बे विमलाम्बुजद्युतिपदामूर्तिं तवातिच्छितम् यत्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यधुर्यातपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपमाश्चर्यतोऽप्याश्चर्यं भुवनेन कस्य कुतुकं पुष्णाति विष्णो विभो तत्ताकृन्मथुरात्मकं तव वपुः सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरतरं नास्ति स्वभक्तेष्वपि तेनाश्यापदकष्टमच्युत विभो त्वत्रूपमानोऽन्यगप्रेमस्थैर्यमयाद चापल्यवादोदभूत् लक्ष्मीस्तावकरामणीयकहृतैवेयं परेष्वस्थिरे तस्मिन्नन्यदपि यदपि प्रमाणमथुना वक्ष्यामि लक्ष्मीपते ये त्वद्ध्यानगुणानुकीर्तनरसा सक्ता हि भक्ता जनाः तेष्वेषावसदि स्थिरैव दयितः
प्रस्तावदा तत्तादरा एवं भूतमनोज्ञतानवसुधा विष्यन्त सन्दोहनम् त्वद्रूपं परचित्रसायनमयं चेतोहरं शृण्वताम् सत्यः प्रेरयते मतिर्मतयते रोमाञ्चयत्यङ्गकम् यासिञ्चत्यपि शीतपाश्वविशरैरानन्दमुच्छोद्भवैः एवं भूततया हि भक्त्यभिहितो योगः स योगद्वयात् कर्मज्ञानमयादृशोत्तमतरो योगीश्वरैर्गीयते सौन्दर्यैकरसात्मके त्वयि खलु प्रेम प्रकर्षात्मिका भक्तिर्निष्ठममेव विश्वपुरुषैर्लक्षारमावल्लभ नियतस्वधर्मचरणै यत्कर्मयोगाभितम् तद्धूरेत्य फलय्यतौपनिषद ज्ञानोपलभ्यं पुनः तत्त्वव्यक्ततया सुदुर्गमतरं चित्तस्य तस्माद्विभो त्वत्प्रेमात्मकभक्तिरेव सततं स्वादीयसी श्रेयसी अध्यायासकराणि कर्मपठलान्याचर्य निर्यन्मलाः बोधे भक्तिपथे तवाप्युचिदताम् आयान्ति किं तावता क्लिश्वा तर्कपथे परन्तव वपुर्ब्रह्माख्यमन्ये पुनः सिद्धात्रत्वमृते विचिन्त्य बहुभिः सिद्ध्यन्ति जन्मान्तरैः त्वद्भक्तिस्तु कथारसामृतझरी निर्मज्जनेन स्वयं सिद्धयन्ती पदवीमक्लेशतस्तन्वती सत्यसिद्धिकरी जयत्ययि विभो सैवास्तु मे त्वत्पदप्रेम प्रौढिरसाद्रता धृततरं वातालयातीश्वर इति श्रीमन्नारायणीये श्रीभगवद्रूपवर्णनं नाम द्वितीयं दशकं समाप्तम् नारायणाखिल गुरु भगवन्नमस्ते नारायणाखिल गुरु भगवन्नमस्ते अथ तृतीयं दशकं भगवत्स्वरूपवर्णनम् भक्तिप्रार्थना च भक्तस्वरूपवर्णनम् पठन्तो नामानि प्रमदभरसिन्धौ निपतिताः स्मरन्तो रूपं ते वरद कथयन्तो गुणकथाः चरन्तो ये भक्तास्त्वयि खलु रमन्ते परममून् अहं धन्यान् वन्दे समधिगतसर्वाभिरचितान् गदक्लिष्टं कष्टं तव चरणसेवारसभरेभ्य न भरेभ्यासक्तं चित्तं भवति बत विष्णो कुरुतया भवत्पादां भोजस्मरणरसिको नाम निवहान् अहं गायं कुहचन विवत्स्यामि विचले कृपाते जाता चेत्किमिव न हि लभ्यन् तनुभृतां मदीयक्लेशौघप्रशमनदशा नाम कियती न के लोकेऽस्मिन् निशमयि शोकाभिरहिताः भवद्भक्ता मुक्ता सुखगतिं न सक्ता विदधते भवद्भक्ता मुक्ता सुखगतिमसक्ता विदधते मुनिप्रौढारूढा जगति खलु गूढात्मकतयः भवत्पादाम्भोजस्मरणविरुचो नारदमुखाः चरन्दीशस्वैरं सततपरिनिर्भासकरचेत् सदानन्दाद्वैतप्रसरपरिमग्नाः किमपरम् भवद्भक्तिस्थिता भवतु मम सैव प्रशमये अशेषक्लेशौखं न खलु हृदि
सन्देहकणिका न चेद्व्यासस्योक्तिस्तव च वचनन्नैकमवचः भवेन्मिथ्यारध्या पुरुषवचनप्रायमखिलम् भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात् किमप्यारूढा चेत् अखिलपरितापप्रशमनी पुनश्चान्ते स्वान्ते विमलपरिबोधोदयमिलन् महानन्दाद्वैतं विशदि किमतः प्रार्थ्यमपरम् विधूय क्लेशान् मे कुरु चरणयुग्मन् धृतरसम् भवत्क्षेत्रप्राप्तौ करमकुचितै पूजनविधौ भवन्मूर्त्यालोके नयनमथते पादतुलसी परिघ्राणे घ्राणं श्रवणमपि ते चारुचरिते प्रभूदाधिव्याधिप्रसभचलिते मामहृदि त्वदीयं तद्रूपं परमसुखचिद्रूपमुदीयात् उदञ्चत्रोमाञ्चो गलितबहुहाश्चाश्रु निवहः यथा विस्मर्यासं दुर्वशमपीडा परिभवान् मरुद्गेहाधीशत्वयि खलु पराञ्चोऽपि सुखिनः भवत्स्नेही सोऽहं सुबहु परितप्ये च किमिदम् अकीर्तिस्ते मा भूद्वरद कदभारं प्रशमयन् भवद्भक्तोत्तं सं झटिति कुरु मां कंसतमन किमुक्तैर्भूयोभिस्तव हि करुणा यावदुदीयात् अहं तावद्देव प्रहितविविधात् प्रलपितः पुरः तृप्ते पादे वरद तव नेष्यामि दिवसान् यथा शक्तिर्व्यक्तन् नतिनुतिनिषेवा विरचयन् इति श्रीमन्नारायणीये भक्ति प्रार्थना च भक्तस्वरूपवर्णनम् भक्तिप्रार्थना चेति तृतीयं दशकं समाप्तम् नारायणाखिल गुरु भगवन्नमस्ते नारायणाखिल गुरु भगवन्नमस्ते अथ चतुर्थं दशकम् अष्टाङ्गयोगवर्णनम् योगसिद्धिवर्णनं च कल्यता मम कुरुष्वदावतीं कल्यते भवतुपासनय्यया कष्टमष्टविधयोगचर्यया पुष्टया तव तुष्टिमाप्नुयाम् ब्रह्मचर्यदृढतादिविद्यमैराप्लवादिनियमैश्च पाविताः कुर्महे दृढममीषुखासनम् पङ्गजाद्यमपि वा भवत्पराः तारमन्तरनुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषया तथा बहुवृत्या स्महे भवदुपासनोन्मुखाः अस्फुटे वपुषिते प्रयत्नतः धारयेमधिशनामुहुर्मुहुः तेन भक्तिरसमन्तरार्द्रताम् उद्वहेम भवदङ्घ्रिचिन्तकाः निस्फुटावयवभेदसुन्दरम् त्वद्वपुः सुचिरशीलनावसात् अश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वदाश्रयाः ध्यायतां सकलमूर्तिमीदृशी उन्मिषन्मधुरता सुधात्मनाम् सान्द्रमोदरस्वरूपमान्तरम् ब्रह्मरूपमयि देव भासते तत्समास्वदनरूपिणी स्थितिं त्वत्समाधिमयि विश्वनायक आश्रिता पुनरतः परुच्युतौ आरभेमहि च धारणादिकम् इत्थमभ्यसननिर्भरो लसत्वत्परात्मसुखकल्पितोत्सवा मुक्तभक्तकुलमौलितां गता सञ्चरेम सुखनारदादिवत् त्वत्समाधिविजये तु यः पुनर्वंशुमोक्षरसिकः क्रमेण वा
योगवश्यमनिलं शटाशयैरुन्नयद्यजशुचुम्नया शनैः लिङ्गदेहमपि सन्त्यजन्नतः लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुपिकीतुमुग्धः सार्धमेव करणैर्निरीयते जुषा च दैवतैः प्रापितोरविपदं भवत्परः मोदवान् ध्रुवपदान्तमीयते आस्थितोत महरालये यदा शेषवक्त्रदहनोष्मनाद्यते ईयते भवतृपाश्रयस्तदा वेधसः पदमतः पुरैव वा तत्र वा तव पथे तवावसन् प्राकृतप्रलयेति मुक्तताम् स्वेच्छया खलु पुरा विमुच्यते सौविभिद्य जगदण्डमोजसा तस्य चक्षितिपयो महो निलध्यः महत्प्रकृतिसप्तकावृतिः तत्ततात्मकतया विशन् सुखीयादिके पदमनावृतौ विभो अच्छिरादिकदिमीदृशी व्रजन् विच्युतिन्न भजते जगत्पते सच्चिदात्मक भवद्गुणोदयानुच्चरन्तमनिलेश पाहि माम् इति श्रीमन्नारायणीये अष्टाङ्गयोगवर्णनम् योगसिद्धिवर्णनं चेति चतुर्थं दशकं समाप्तं नारायणाखिल गुरु भगवन् नमस्ते नारायणाखिल गुरु भगवन् नमस्ते अथ पंचमं दशकं विराट पुरुषोत्पत्तिवर्णनं व्यक्ताव्यक्तमिदन्न किञ्चित् भवत्प्राकृत प्रक्षये मायायां गुणसाम्यरुद्धविकृतौ त्वय्यागतायालयम् नो मृत्युश्च तथामृतं च समभूनाप्नोह नो नान्हो नो मृत्युश्च तथामृतं च नान्हो न रात्रि स्थितिः तत्रैकस्त्वमशिष्यता किल परानन्दप्रकाशात्मना कालः कर्म गुणाश्च जीवनिवहा विश्वं च कार्यौ विभो चिल्लीलारतिमेयुषि त्वयि तदा निर्लीनता माययुः माययुः कालः कर्म गुणाश्च जीवनिवहा विश्वं च कार्यौ विभो चिल्लीलारतिमेयुषि त्वयि दत्ता निर्लीनता माययुः तेषानैव वदन्त्य सत्त्वमयि भो शक्त्यात्मना तिष्ठताम् नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः एवं च द्विपराधकालविगता वीक्षांसु सुक्षात्मिकां विभ्राणे त्वयि चुक्षुभे त्रिभुवने भावाय माया स्वयं मायातः खलु कालशक्तिरखिला पृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधुस्तस्या सहायक्रियाम् माया सन्निहितो प्रविष्ट वपुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधिताथ भवता संचोदिताच्च स्वयं माया सा खलु बुद्धितत्त्वमसृज योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानः स्वयं जीवेऽस्मिन् खलु निर्विकल्पमहमित्युद्बोधनिष्पादकः चक्रेऽस्मिन् सविकल्पबोधकमहत्तत्त्वं महान् खल्वसौ सम्पुष्टन् त्रिगुणैस्तमोति बहुलं विष्णो भवत्प्रेरणात्
सोऽहं च त्रिविधतामासाध्य वैकारिकः भूयस्तैजसतामसाविति भवनाद्येन सत्त्वात्मना देवानिन्द्रियमानिनो हृददिशा वातार्थपा भाष्यस्विनः वह्नीन्द्राच्युतमित्रकान् विथु वितुः श्रीरुति वह्नीन्द्राच्युतमित्रकान् विथु विथिः श्रीरुद्रशारीरकान् भूमन्मानसबुद्ध्यहङ्कृतिमिलच्चित्ताख्यवृत्त्यन्वितम् तच्चान्तःकरणौ विभो तव फलात् तत्त्वांश एवासृजत् जातस्तैजसतो दशेन्द्रियगणस्तत्तामसांशात् पुनः तन्मात्रन्नभसो मरुत्पुरपते शब्दो जनित्वत्फलात् शब्दाद्योम ततः ससज्जित विभो स्पर्शन् ततो मारुतम् तस्माद्रूपमथो महोदचरसं तोयं च गन्धं महीम् एवं माधव पूर्वकलनाथाद्याद्य धर्मान्वितं बोधग्राममिमं त्वमेव भगवन् प्राकाशयस्तामसात् एते भूतगणास्तथेन्द्रियगणा देवा च जाता पृथक् नोषे कुर्भुवनाण्डनिर्मितिविधौ देवैरमीभिस्तथा त्वन्नानाभितशुद्धिभिर्नुदगुणतत्त्वान्यमूल्या विशन् चेष्टाशक्तिमुदीर्यता निकटयन् हैरण्यमण्डौ व्यधाः अण्डन् तत्खलु पूर्वसृष्टसलिले तिष्ठत्सहस्रं समाह निर्भिन्दन्न कृताश्रदृक्षश जगद्रूपौ विराटाह्वयम् साहस्रैः करपादमूर्धनिवहैः निःशेष जीवात्मकः निर्घातोऽसि मरुत्पुराधिपसमां त्रायस्व सर्वामयात् इति श्रीमन्नारायणीये विराट् पुरुषोत्पत्तिवर्णनम् पंचमं दशकं समाप्तम् नारायणाखिल गुरु भगवन्नमस्ते नारायणाखिल गुरु भगवन्नमस्ते अथ षष्ठं दशकं विरादेहस्य जगन्नामम् एवं च दुर्दश जगन्मयतां गतस्य पातालमीश तव पादतलौ वदन्ति पादोत्वदेशमपि देवरसातलन्ते गुल्भत्वयं खलु महातलमद्भुतात्मन् जङ्घे तलातलमथो सुतलं च जानु पिञ्चोरुभागयुगलौ तलातले द्वे शोणीतलं छखनमम्बरमङ्गनाभिः पक्षश्च शक्रनिलयस्तव चक्रपाणे ग्रीवामहस्तव मुखं च जनस्तपस्तु कालं शिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयतनो जगदाश्रितैरभ्यन्यैर्निबद्धवपुषे भगवन्नमस्ते त्वद्ब्रह्मरन्ध्रपदमीश्वर विश्वकन्द छन्दांसि केशवघनास्तव केशपाशाः उल्लासि चिल्लियुगलं गृहिणस्य गेहं पक्ष्मानि रात्रिदिवसौ सविता च नेत्रे निःशेष विश्वरचना च कटाक्षमोक्षः कर्णौ दिशोऽश्वियुकुलं तव नासिके त्वे लोभद्रवे च भगवन्नथरोत्तरोष्टौ तारागणाश्च शमनश्च दंशा दशनाक्षमनश्च दंशा मायाविलासहसितं श्वसितं समीरः जिह्वा जलौ वचमनि वचनमीश सकुन्तपङ्क्तिः सिद्धातय स्वर्गना मुखरन्ध्रमग्निः देवा भुजास्तनयुगं तव धर्मदेव देवः पृष्ठन् त्वधर्मह्यदेव मनःसुतांशुः अव्यक्तमेव हृदयाम्बुजमम्बुजाक्ष
कुक्षिः समुद्रनिवहा वसनन्तु सन्ध्ये क्षेपः प्रजापतिरसौ वृषणौ च मित्रः क्षोणीस्थलं मृगगणाः पदयो नखास्ते अस्युष्टसैन्धवमुखा गमनन्तु कालः विप्रादिवर्णभवनौ वदनाब्जबाहू चारूरुयुग्मचरणं करुणाम्बुधे ते करुणाम्बुधे ते संसारचक्रमयि चक्रधरक्रियास्ते वीर्यं महासुरगणोऽस्ति कुलानि शैलाः नार्यस्सरित्समुदयस्तरवश्चरोम जीयादितौ वपुरनिर्वचनीयमीश ईदृग्जकन्मयवपुस्तव कर्म भाजां कर्मावसानसमये शमनीयमापुः तस्यान्तरात्मवपुषे विमलात्मने ते पातालयाधिपनमो सुनिरुन्धिरोगान् इति श्रीमन्नारायणीये विरादेहस्य जगदात्मत्ववर्णनं नाम षष्ठं दशकं समाप्तम् नारायणाखिल गुरु भगवन्नमस्ते नारायणाखिल गुरु भगवन्नमस्ते अथ सप्तमं दशकं हिरण्यगर्भोद्भत्तिवर्णनं वैकुण्ठदर्शनं च एवं देव चतुर्दशात्मकजगद्रूपेण जातः पुनः तस्योर्ध्वं खलु सत्यलोकनिलये जादोऽसि धाता स्वयं यं शंसन्ति हिरण्यगर्भमखिल त्रैलोक्यजीवात्मकम् यो भूस्फीतरजो विकारविकसन् नानासिसृक्षारसः सोऽयौ विश्वविसर्गदत्तुहृदयः सम्पश्यमानः स्वयं बोधं कल्वनवाप्य विश्वविषयं चिन्ताकुलस्तस्तिवान् तावत्त्वं जगतां पते तपतपेत्येवं हि वैहायसी वाणी मे नमशिश्रवश्रुतिसुखां कुर्वन्स्तपः प्रेरणाम् कोऽसौ मावदत्पुमानिति जलापूले जगन्मण्डले दिक्षुर्वीक्ष्य किमप्यनीक्षितवता वाक्यार्थमुत्पश्यता दिव्यौ वर्षसहस्रमात तपसा तेन त्वमाराधितः तस्मै तर्षितवानसि स्वनिलयं वैकुण्ठमेकाद्भुतम् माया यत्र कदापि नो विकुरुते भाते जगद्भ्यो बहिः शोकक्रथो विमोहसाध्वसमुखा भावास्तु दूरङ्गताः सान्द्रानन्दझरी च यत्र परमज्योतिः प्रकाशात्मके तत्ते धाम विभावितौ विजयते वैकुण्ठरूपौ विभो यस्मिन्नाम चतुर्भुजा हरिमनिष्यामावता दद्विषः नानाभूषणरत्नदीपितदिशो राजद्विमानालयाः भक्तिप्राप्त तथाविथोन्नतपदा दीव्यन्ति दिव्या जनाः तत्ते धाम निरस्त सर्वशमलौ वैकुण्ठरूपञ्जयेत् नानादिव्यवधूजनरैर्भिवृता विद्युल्लता तुल्यया विश्वोन्मादनहृद्यगात्रलतया विद्योदिता शान्तरा तत्पादाम्बुजसौरभैककुतुकाल्लक्ष्मी स्वयं लक्ष्यते यस्मिन् विस्मयणीय दिव्यविभवान् तत्ते पदं देहि मे तत्रैवं प्रतिदर्शिते निजपते रत्नासनाध्यासितम् भास्वत्कोटिलसत्किरीटकटकाद्या कल्पदीप्राकृति श्रीवत्साङ्कितमातकौस्तुभमनिच्छायारुणङ्कारणम् विश्वेशान् तव रूपमैक्षतविधिस्तत्ते विभो भातु मे कालाम्भोदकलाय कोमलरुचि चक्रेण चक्रन् दिशाम् आरुह्वानमुद्धारमन्दहसि तस्यन्तः प्रसन्नाननम् राजत्कम्बुगदारि पङ्कजधर श्रीमद्भुजामण्डलम् षष्ठुस्तुष्टिकरौ वपुस्तव विभो मद्रोगमुद्वासयेत् दृष्ट्वा सम्पृदशं
कमलभूस्वत्पादपाथोरुके हर्षावेशवशौ वदो निपतितः प्रीत्या कृतार्थी भवन् जानासेव मनीषितं मम विभो ज्ञानं तथा पादय द्वैताद्वैतभवत्स्वरूप परमित्याचष्टतं त्वां भजे माताम्रे चरणे विनम्रमथतं हस्तेन हस्ते स्पृशन् बोधस्ते भविता न सर्गविधिभिर्बन्धोऽपि सञ्चायते इत्याभाष्यकिरं प्रतोष्य नितरान् तच्चित्तगूढस्वयं सृष्टौ तं समुदैरयः स भगवन्नुल्लासयोल्लाकताम् इति श्रीमन्नारायणीये हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं चेति सप्तमं दशकं समाप्तं नारायणाखिल गुरु भगवन्नमस्ते नारायणाखिल गुरु भगवन्नमस्ते अथ अष्टमं दशकं प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं च एवं तावत् प्राकृतप्रक्षयान्ते रामे कल्पे यादिने लब्धजन्मा ब्रह्मा भूयस्त्वत्त एवाप्यवेदान् सृष्टिं चक्रे पूर्वकल्पोपमानां सोऽयं चतुर्युगसहस्रमितान्यहानि तावन्मिताश्च रजनीर्बहुशो निनाय निद्रात्यसौ त्वयि निलीय समं स्वशुष्टये नैमित्तिकप्रलयमा पुरतोऽस्य रात्रिम् अस्मादृशां पुनरहर्मुखकृत्य तुल्यां सृष्टिं करोद्यनुदिनं स भवत्प्रसादात् प्राब्रह्मकल्पजनुषां च परायुषान्तो सुप्तप्रबोधनसमासितदाभिसृष्टिः मथुना स्ववयोद्धरूपम् एकं परार्थमतिवृत्य हि वर्तते सौ तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चाद्दिनावतरणे च भवद्विलासान् दिनावसानेऽथ सरोजयोनिः सुषुप्तिकामस्त्वयि सन्निलीये जगन्ति चत्वच्चतरं समीयुः तदेदमुमे कार्णवमास विश्वम् तवैव शेषे फणिराजिशेषे जलैकशेषे भुवने स्म शेषे आनन्दसान्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा कालाख्यशक्तिं प्रलयावसाने प्रबोधयेद्या विशताखिलादौ त्वया प्रसुप्तं परिसुप्तशक्तिव्रजेन तत्राखिलजीवकाम्ना चतुर्युगानां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्तिः प्रथमः प्रबुद्धा प्राबोधयत्वां किल विश्वनाथ विबुध्य च त्वं जलगर्भशायिन् विलोक्य लोकानखिलान् प्रलीनान् तेष्वेव सूक्ष्मात्मतया निजान्तस्थितेषु विश्वेषु तथा तदृष्टिम् ततस्त्वदीयादयिनाभिरन्ध्रात् उदञ्चितं किञ्चन दिव्यपद्मं निलीननिःशेषपदार्थमाला शङ्खेपुरूपं मुकुलायमानं तदेतदम्भोरुहगुद्मलन्ते कलेवराद्यो यपते प्ररूतं बहिर्निरीतं परितस्फुरद्भिः तथामभिद्वा तमलन्यकृन्तत् सम्फुल्लपत्रे नितरा विचित्रे तस्मिन् भवद्वीर्यधृते सरोजे सपद्मजन्मा विचिरा विरासीत् स्वयं प्रबुद्धा किल वेदराशिः अस्मिन् परात्मन्ननुपात्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमामरोगराशिं निरुन्धि वातालयवास विष्णो इति श्रीमन्नारायणीये प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं चेति अष्टमं दशकं समाप्तं नारायणाखिल गुरु भगवन्नमस्ते नारायणाखिल गुरु भगवन्नमस्ते
अथ नवमं दशकं जगत्सृष्टिवर्णनम् सिद्धः स कमलोद्भवस्तव हि नाभिपङ्केरुहे कुतस्विदितमम्बुधा उदितमित्यनालोकयन् तदीक्षणकुतूहला ततिथिसौ विवृत्ताननः चतुर्वदनतामगाविकसदष्टदृष्ट्यम्बुजा महानवविभूमितं कमलमेव तत्केवलं विलोक्य तदुपाश्रयन् तव तनुं तु नालोकयन् क एष कमलोदरे महति निस्सहायोऽप्यहम् कुतस्वितमम्बुजं समदनीति चिन्तामगात् अमुष्वहि सरोरुहः किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयस्य खलु नालरन्त्राध्वना स्वयोगबलविद्यया समवर्हुभवान् रौद्रदेवी त्वदीयमतिमोहनन् मदिमोहनन् न तु कलेबरं दृष्टवान् ततः सकलनालिका विवरमार्गगो मार्गयन् त्रयस्य शतवत्सरं किमपि नैव सन्दृष्टवान् निवृत्य कमलोदरे सुखनिषन्न एकाग्रभिः समाधिबलमादथे भवदनुग्रहीताग्रही शतेन परिवत्सरैर्दृढसमाधिबन्धो न स प्रबोध विशदीकृतस्य खलु पत्मिनीं सम्भव अदृष्टचरमद्भुतं तव हि रूपमन्ददृशा यचस्व परिदुष्टभूभुजपभोग भागाश्रयम् किरीटमकुटोल्लसत्कटकहारकेयूरयुं मणिस्फुरितमेकलं सुपरिवीतपीताम्बरम् कलाय कुसुमप्रभं कलतलोलसत्कौस्तुभम् वपुस्तदै भावये कमलचन्दने दर्शितम् श्रुतिप्रकरदर्शितप्रचुरवैभव श्रीपते हरे जय जय प्रभो पदमुपैषि विश्वादिशोः कुरुष्व धियमाशु मे भुवननिर्मितौ कर्मताम् इति त्रिविनवर्णित स्वगुणबन्धिमा पाहि माम् प्रभस्व भुवनत्रयी रचन दक्षतामक्षतां कृपाणमदनुग्रहं कुरु तपश्च भूयो विजये भवद्वखिल साधनी मञ्च भक्तिरभ्युत्कटे तुदित्य कटे च्युतिर्यगिरमादधामुदीतचेतसौ वेतसम् शतं कृततपासतस्य खलु दिव्यसंवत्सरान् अवाप्य च तपोबलं मतिबलं च पूर्वाधिकम् उतीक्ष किल कम्पितं वयसि पङ्गजौ वायुना भवद्भलविजृम्भितः पवनपाथसीपीतवान् तवैव कृपया पुनः सरसिजेन तेनैव सह प्रकल्प्य भुवनत्रयीं प्रभृते प्रजानिर्मितौ तथाविध कृपाभरो गुरुमरुत्पुराधीश्वर त्वमाशु परिपाहि मां हृदयोक्षितैरीक्षितैः इति श्रीमन्नारायणीये जगत्सृष्टिवर्णनं नाम नवमं दशकं समाप्तम् नारायणाखिल गुरु भगवन्नमस्ते नारायणाखिल गुरु भगवन्नमस्ते अथ दशमं दशकं समाप्तम् सृष्टिवैविध्यवर्णनम् वैकुण्ठवर्धित फलोद्ध भवत्प्रसादात् अम्भोजयो निरसृज किल जीवदेहान् स्थास्नोमि भूरुहमयानि तथातिरश्चाम् जातिं मनुष्यनिवहानपि देवभेदान् विद्याग्रहाभिममतिराकविकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधां ससृष्वा उद्धामतामसः पदार्थविधानतूनः तेने त्वदीयचरणस्मरणौ विशोध्यै तावत् ससज्ज मनसा सनकं सनन्दं भूयः सनातनमुनिं च सनत्कुमारम् ते सृष्टिकर्मणि तु तेन नियुज्यमानाः तत्पादभक्तिरसिका जगृपूर्णवाणी तावत्र कोपमुदितं प्रतिरुन्धतोऽस्य भ्रूमत्यतो जनिमृदो भवदेकदेशः नामानि मे कुरु पदानि च हाविरिमुचे
यादौ रुरोदगिलतेन समुद्रनामा एकादशाह्वयतया च विभिन्नरूपम् रुद्रौ विधाय दयिता वनिता च दत्त्वा तावन्यदत्त च पदानि भवत्रनिम्नः प्राह प्रजा विरचनाय च सादरम् रुद्राभिसुष्टभयता सङ्गशं सम्पूज्यमान भुवनत्रयभीतचेताः मा प्रजासु च तपश्चर मङ्गलाये याचष्टतं कमलभूद्भवदीरितात्मा तस्याथ सर्गरसिकस्य मरीचिरकृः तत्राङ्गिरा क्रतुमुनिः पुलः पुलस्त्यः अङ्गादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन् भवदङ्कृदासः धर्मादिकानपि सुजन्मथ कर्मदञ्च कर्दमञ्च वाणी विधाय विचिरङ्गज संकुलोभो त्वद्बोधितैस्तनकदक्षमुखैस्तनूजैः उद्बोधियश्च विरराम तमो विमुञ्चन् वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन् निजाननगणात् चतुराननोऽसौ पुत्रेषु तेषु विनिधाय स सर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितो भूत् जानन्युपायमथ देहमजो विभज्य श्रीपुंसभावमभजन्मनु तत्त्वभूभ्याम् ताभ्यां च मानुषकुलानि विवर्धयन् स्वम् गोविन्दमारुतपुरेश निरुन्तिरोपाम् इति श्रीमन्नारायणीये सृष्टिवैविध्यवर्णनं नाम दशमं दशकं समाप्तं नारायणाखिल गुरु भगवन् नमस्ते नारायणाखिल गुरु भगवन् नमस्ते अथ एकादशं दशकं समाप्तम् एकादशं दशकं सनगादीना वैकुण्ठप्रवेशवर्णनं जय विजयशापवर्णनं हिरण्यकशिभू हिरण्योत्पत्तिवर्णनं च क्रमेण सर्गे परिवर्धमाने तथापि दिव्या सनगादयस्ते भवद्विलोकाय विकुण्ठलोकं तपेदिरे मारुतमन्दिरेश मनोजनैश्रेयसगाननाद्यैः अनेकवापी मणिमन्दिरैश्च अनोपमन्तं भवतो निकेतं मुनीश्वरा प्रापुरतीतकक्ष्याः भवद्दिदृक्षूर्भवनौ विविक्षो स्वास्थौ जयस्तां जयोऽभ्यरुन्ताम् तेषां च चित्ते पदमापकोपः सर्वं भवत्प्रेरणयैव भूमन् वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ युवान् दैत्यगतिं भजेतम् इति प्रशक्तौ भवदाशयौ तौ हरिस्मृतिर्नो स्मृतिर्नेमतुस्तान् नेमतुस्तान् तदेतताज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष खगेश्वरां सापि च चारुबाहुः आनन्दयंस्तामभिराममूर्त्या व्यासाद्यैर्भिस्पृहतो मुनीन्द्रान् अनन्यनाथावतपाशदौ तौ तन्त्रं भवैस्रभिर्मा उपेतमित्यातकृपन्यगादीः त्वदीयभृत्यावध काश्यपातौ सुरारिवीरावुदितौ द्वौ पञ्चासमुत्पादनकष्टचेष्टौ यमौ च लोकस्य यमाभिवाण्यौ हिरण्यपूर्वः पशिभुः किलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नाथमशेषलोकम् दुषान्यरुन्थान् च वासनान्तौ तयो हिरण्याक्षमहासुरेन्द्रः प्रणाय धावन्नवाप्तवैरी भवत्प्रियाक्ष्मां सलिले निमज्य चचार गर्वादिनदन् गदावान् ततो जलेशात् सदृशं भवन्तं निशम्य बभ्राम कवेशयं स्वां भक्तैकदृश्यस्य कृपाणिथे त्वं विरुन्धिरोगानृतालयेश
इति श्रीमन्नारायणीये सनगादीना वैकुण्ठप्रवेशवर्णनं जय विजयशापवर्णनं हिरण्यकशिपो हिरण्याक्षोत्पत्तिवर्णनं चेति एकादशं दशकं समाप्तं। नारायणाखिल गुरु भगवन् नमस्ते। नारायणाखिल गुरु भगवन् नमस्ते। अथ द्वादशं दशकं वाराहावतारम् भूयुद्धरणवर्णनं वर्णनम् स्वायम्भुवो मनुरथो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्नां षष्ठारमापशरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मय्यव निर्निमग्ना स्थानं सरोज भवकल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभोः अम्भोरुहाक्ष तव पादयुगौ व्यचिन्ते आहा विभो जलमहन्नपि वं पुरस्तात् अद्यापि मज्जति महीतिमहं करोमि इत्तन्वदङ्घ्रियुगलं शरणय्यतोऽस्य नासापुटा समभव शिशुकोलरूपी अङ्गुष्ठमात्रव पुरुत्पतितः पुरस्तात् भूयोतकुम्भिशतदृशः समजुम्भतास्त्वम् अभ्रे तथा विथमुतीक्ष भवन्तमुच्चैः विस्मेरता विचिरगा सहसूनुभिः स्वैः कोसावचिन्त्यमहिमा किटिरुचित्यो मे नासापुटा किमु भवेत जितस्य माया इत्थौ विचिन्तयति कातरी शैलमात्रः सद्यो भवन् किल जगज्जितघोरघोरम् दन्ते निनादमुपकर्ण्य जनस्तपस्थाः सत्यस्थिताश्च मुनयो नुनुवुर्भवन्तम् तत्स्तोत्रहर्षुलमनाः परिणद्य भूयः तोयाशयौ विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसादितरिधूम्रविधूतरोमा प्रोक्षिप्तवालधिरवान् रवाङ्घोरघोनः पूर्णप्रदीनजलदः परिपूर्णदक्ष्णा स्तोतॄन्मुनीं शिशिरयन् भवतेरिथत्वम् अन्तर्जलन् तदनुशङ्कुलनक्रचक्रं भ्राम्यत्तिमिङ्गिलकुलं कलुषोर्मिमालम् आविश्य भीषणरवेन रसातलस्तान् आकम्पयन् वसुमती मगवेशयस्त्वं दृष्ट्वा दैत्यहतकेन रसातलान्ते सौवेशितान् झटिति कूटकिटे विभो त्वम् आपादुकानविघ्नय्य सुरारिकेतान् खेटान् तं शाङ्कुरेण वसुधाम तथा सलीलम् अभ्युद्धरन्नततरान् दशनाग्रलग्नमुस्ताङ्कुराङ्कित इवाधिकपीवरात्मा ऊर्धूतकोरसलिला जलधेनुकञ्चन् क्रीडावराह वपुरीश्वरः पाविरोगात् इति श्रीमन्नारायणीये वराहावतारं भूयुक्तवर्णनं चेति द्वादशं दशकं समाप्तं। नारायणाखिल गुरु भगवन् नमस्ते। नारायणाखिल गुरु भगवन् नमस्ते। अथ त्रयोदशं दशकं समाप्तं। हिरण्याक्षवथवर्णनम् हिरण्याक्षं तावत् वरद भवदन्वेषणपरं चरन्तं शावत्थे वयसि निजजङ्घा परिमिते भवद्भक्तो गद्वा कपटपडुधीनारकमुनिः शनैरुचेन नन्दन् तनुजमपि निन्दं स्तव बलम् समायावी विष्णु हरति भवदीया वसुमती प्रभो कष्टं कष्टं किमितमिति तेनाभिगतितः न तन्क्वासौ क्वासामिति स मुनिना दर्शितपतः भवन्तं सम्प्रापद्धरणिधरमुत्यन्तमुदगात् अहो हारण्योऽयं मृगः इति हसन्तं वपुतरैः दुरुक्तैरित्यन्तं दितिश्रुतमवज्ञाय भवन् महीं दृष्ट्वा दंष्ट्राशिरसि चकितां स्वेन महसा भयोधावाधय प्रसभ
मृतयुङ्खा मृथवितौ गदापाणौ दैत्ये क्रमपि हि गृहीतोन्नततः नियुद्धेन क्रीडन् कटकटरवोत्कृष्टवियता प्रणालो कौत्सुक्या मिलति सुरसङ्ख्ये त्रितममुं निरुन्ध्या सन्त्याथ प्रथममिते धात्र जगतिशे गदोन्मर्ध्येदस्मिन् तव खलु कदा यन्ति चिबुवः गदाघादाद् भूमौ झटिति पतितायमाहः भोः ऋतुस्मेरास्यस्त्वं तनुजपुटु निर्मूलनचनं महासक्रं श्रुत्वा करभुवि तद्धो नो रुचिते ततः शूलं ततः शूलं कालप्रमुतिमरुषि दैत्ये विसृजति त्वयिच्छिन्दत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्या स खलु वितुतं त्वां समतनोत् कलन्माये माया त्वयि किल जगन्मोहनकरीः भवच्चक्रज्योतिष्कनलवनिपातेन विच्युते ततो माया चक्रे विचत घनरोषान्तमनसं गरिष्ठाभिर्मुष्टि प्रकृतिभिरभिघ्नन्तमसुरम् स्वपादाङ्कुष्ठेन श्रवणपदमूलनिरवधिः महाकाय सोऽयं तव चरणपादप्रमथितः कलद्रक्तो वक्त्राथ पत ऋषिभिः श्लाघित हतिः तदा त्वामुद्धाम प्रमदभरविद्योतिहृदयाः मुनीन्द्रासान्द्राभिस्तुतिभिरनु स्तुतिभिरनुवन्नतवतनुम् त्वचिच्छन्दो रोमस्वपि कुशगणश्चक्षुषी पृथं चतुर्भूतारोङ्क्रहौ सुखपि वदने चोदरयिडा गृहाजिह्वायान्ते परपुरुषकर्णे च समसाः विभो सोमो वीर्यौ वरदकलदेशेऽप्युपसदः मुनीन्द्रैरित्यादिस्तवनमुखरैर्मोदितमनाः महीयस्या मूर्ध्या विमलतरकीर्त्या च विलसन् सदिष्ण्यं सम्प्राप्तः सुखरसविहारि मथुरिपो निरुध्यारोगं मे सकलमपि वातालयपते इति श्रीमन्नारायणीये हिरण्याक्षवथवर्णनं नाम त्रयोदशं दशकं समाप्तम् नारायणाखिल गुरु भगवन्नमस्ते नारायणाखिल गुरु भगवन्नमस्ते अथ चतुर्थं दशकं कपिलोपाख्यानं नाम कपिलो अवतारम् कपिलावतारं कपिलोपाख्यानं वर्णनं समनुसृततावकाङ्कृद्मः समनुः पङ्कजसम्भवाङ्गजन्मा निजमन्तरमन्तरायहीनं चरितन्ते कथयन् सुकन्दिनाय समये खलु तत्र कर्दमाज्ञः गृहिणच्छाय भवस्तदीयवाचा ऋतसर्गरसो निसर्गरम्यं भगवं स्वामयुतं समाशिषेवे गरुडोपरि कालमेघकम्रं विलसत्के विसरोजपाणिपद्मम् असितो लसिताननौ विभो त्वं वपुरा विस्फुरुषे स्म तद्दमाय सुभते कुलभावृताय तस्मै मनुपुत्री दयिता न वापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुभृग्य निर्गतो भूः समनुशतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवदीरितनारदोपदिष्टः समगाद्गर्दममागदिप्रतीक्षम् मनुनोपहृतां च देवहूतिं तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्शननिवृतोऽपि तस्यां कृतशुश्रूषुणया दतौ प्रसादम् सपुनस्त्वदुपासनप्रभावात् दयिता कामकृते कृते विमाने अनिताकुलसङ्कुलो नवात्मा
व्यहरद्देवपथेषु देवहूत्या शतवर्षमथव्यतीत्य सोऽयं नवकन्या समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ताहितकृत्वज्जन जननोत्सुकान्यवासीत् निजभद्रुगिरा भवन्निषेवा निरतायामथ देवदेवहूत्याम् कपिलत्वमदा यथा जनानां प्रथयिष्यन् परमात्मतत्त्वविद्यां मानमेयुषि तब्दमे प्रसन्ने मदसर्वस्वमुपाधिसञ्जनन्यै कपिलात्मकवायुमन्दिरेश सरितं त्वं परिपाहि मां गतौघात् इति श्रीमन्नारायणीये कपिलोपाख्यानं कपिलावतारवर्णनं नाम चतुर्थं दशकं समाप्तं। नारायणाखिल गुरु भगवन्नमस्ते। नारायणाखिल गुरु भगवन्नमस्ते। अथ अथ पंचमं दशकम्। अथ पंच पंचदशं दशकं कपिलोपदेशवर्णनं नाम कपिलोपदेशः। मतिरिह गुणसक्ता बन्धवृत्तेष्वसक्ता बन्धवृत्तेषु सक्तात् अथ अवमृत ऋतुवरुन्धे भक्तियोगस्तु शक्तिं महतनुगमलभ्या भक्तिरेवात्र साध्या कपिलतनुरुचित्वं देवहूत्यै न्यगादीः प्रकृतिमहदहङ्काराश्च मात्राश्च भूतान्यपि हृदभिद साक्षी पुरुषः पञ्चविंशः इति विदितविभागो मुच्यते सौ प्रकृत्या कपिलतनुरुचित्वं देवहूत्यै न्यगादीः प्रकृतिगतगुणौघैर्ज्ञाज्यते पुरुषोऽयं यदि तु सजति तस्यान् तद्गुणास्तं भजेरन् मदनुभजन तत्त्वालोचनैः साप्यपेयात् कपिलतनुरुचित्वं देवहूत्यै न्यगादीः विमलमतिरुपातैरासनाद्यैर्मतङ्गम् गरुडसमधिरूढन् दिव्यभूषायुधाङ्गम् ऋषितुलिततमालं शीलयेतानुवेदं कपिलतनुरुचित्वं देवहूत्यै न्यगादीः मम गुणगणलीला कर्णनैः कीर्तनाद्यैः मयि सुरसरिदोह प्रत्यचित्तानुवृत्तिः भवति परमभक्तिः सा हि मृत्यो विजेत्री कपिलतनुरुचित्वं देवहूत्यै न्यगादीः अहह बहुलहिंसा सञ्चितार्थै कुटुम्बं प्रतिदिनमनुपुष्णन् श्रीजितो बाललाली विशति हि गृहसक्तो यातनामय्य भक्तः कपिलतनुरुचित्वं देवहूत्यै न्यगादीः युवति छठरि किन्नो जातपोदोऽप्यकाण्डे रसवगलितबोधः पीडयो लङ्घ्यपाल्यं पुनरपि पदमुह्यत्येव तारुण्यकाले कपिलतनुरुचित्वं देवहूत्यै न्यगादीः पितृसुरगणयाजी धार्मिको योग्रहुस्तः स च निपतति काले दक्षिणाघोपकामी मयि निहितमकामं कर्मदूतपथार्थं कपिलतनुरुचित्वं देवहूत्यै न्यगादीः इति सुविदितवेद्यां देवहे देवहूतिं कृतमिति मनुभृत्य त्वं गतो योगिशङ्कैः विफलमतिरथासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थौ वर्तसे प्रागुवीच्यां परम किमु भौत्या तत्पदां भोजभक्तिं सकलभयविनेत्रीं सर्वकामोपनेत्रीं वदसि खलु वृथं त्वं तत्पिथूया मयान्मे कुरु पवनपुरेश त्वय्युपादत्स्वभक्तिम् इति श्रीमन्नारायणीये कपिलोपदेश नाम पंचदशं दशकं समाप्तम्। नारायणाखिल गुरु भगवन्नमस्ते। नारायणाखिल गुरु भगवन्नमस्ते। नमस्ते। Thank you all. Thank you, Shani. Thank you, Prabhuji. Thank you all.